सिंहासन वेदिः पूजा कर्म विद्यार्थे यजमानस्य परिवारस्य सुख शांति समृद्ध्यार्थे धर्म अर्थ काम मोक्षाख्य पुरुष संसिद्ध्यार्थं कायिक वाचिक मानसिक पुरुष संसिद्ध्यार्थं क्षेम स्थैर्य विजय अभय आयु आनंद आरोग्य पाद शिरवर्तन शिरो समस्त क्लेश रोग भय पीड़ा परिहार्थम आरोग्य दीर्घायु चरित्रियादि तारा बारा ग्रह नक्षत्र मंगलसु सर्वे नवाग्रह सम्यक रूपेण फलदा भवन्तु। ओम ओम मर्माणि ते वर्मणा विश्वमस्त्वा राजान तेना ध्रुवस्ताम पुनर्बलियो वरुणस्ते कृणमुदयं तन्वानुदेवा मदन्तु। ओम ओम जेन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वं मनुबध्नामि रक्षमा चलमाचलः रक्षमा चलमाचल पुनस्तुवा द्वितीया रुद्रावसवः समिधत्तां पुनर्ब्रह्माणं हेतनत्व सुखिया सन्तु यजमानस्य कामः कामः। ओम ओम जेन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन ओम गुणस्तुवा द्वितीया रुद्रा वसवः समिधत्तां हेतुया सन्तु यजमानस्य कामः। ओम वर्माणि ते वर्मणाचार्य विश्वमस्त्वा राजा नृपस्तां पुनर्वर्यो वरुणस्ते कृणन्तु जयं तन्वानुदेव मदन्तु। ସେ ଭୋଗଟା ଲାଗିବ, ଏଇ ଭୋଗଟା ଲାଗିବ। ଓମ୍ ଧର୍ମାୟ ନମଃ, ଜ୍ଞାନାୟ ନମଃ, ବୈରାଗ୍ୟାୟ ନମଃ, ଐଶ୍ୱର୍ଯ୍ୟାୟ ନମଃ, ବ୍ରହ୍ମାୟ ନମଃ। ସେଇ ଗୋଟେ। किसको बोल रहे थे? ओम इच्छां विष्णुदेव तारं चाधनं ब्रह्मां। ओम हैदं विष्णुवितेरां समूलमस्य पार्श्वे प्राणाय स्वापाय प्राणाय स्वादाय स्वाय पहले उधर ही था ना, हाँ। अन्वेष्वाय चन्दनमैवेद्यः जलं समर्पयामि। ओम बिग डोर, अब उधर हेड होगा, already there is a door. Big. ओम स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नो पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पति दधातु। ओम चन्दनस्य महापुण्यं पवित्रं पापनाशनं आपदाहृत्य नित्यं लक्ष्मीर्वसति सर्वदा, प्रभुलक्ष्मीर्वसति सर्वदा। ओम बट वो हम लोग मीटिंग 20 MCMC meeting 21st to 25th survey हो गया। ओम याः फलनिर्जा अफला अपुष्पा जातं बृहस्पति प्रशस्तास्थानं मुञ्चन्त कुमहसः। ओम वासुदेवाय। So this one, 21st to 25th, 25th, Monday, Monday, Monday to Friday, any day. We'll just Om नित्यं लक्ष्मी वसति सर्वदा सुपच्यामुखीभ्यं श्रियासनं सुरक्षां तेन सुपर्णाभ्यं भूयात्। ओम कर्माणि ते कर्मणा छादयामि सोमस्तु राजामृतेनामृतस्तां गुरुर्वर्यो वरुणस्ते त्वानुदेव वदन्तु। पुनस्तुवादित्य दुर्गावसवः समिधतां यतश्च संयुक्तमानस्य कामः।